संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम लोगों ने जान लिया कि सवर्ण क्या है। इस पाठ में हम यह सीखेंगे कि सूत्र का अर्थ कैसे जाना जाता है। सर्वेषां वः स्वागतम्। ह्यस्तनपाठे कश्चन प्रश्नः कृतः, तस्य उत्तरं दातव्यं। कः प्रश्नः कृतः इति अपि स्मरन्ति? भवती कथयतु। माहेश्वर सूत्रे सर्वे स्वराः न संगृहीताः, तत्र कारणं किम् इति भवता वक्तव्यम् आसीत्। स्वरबोधकानि तत्र सूत्राणि सन्ति, 4 सूत्राणि, किन्तु तेषु सूत्रेषु सर्वे स्वराः न संगृहीताः, अतः तेषां संग्रहः कथम् इति प्रश्नः तेन महोदयेन कृतः। तत्र उत्तरं दातुम् उद्युक्तः अहं स्थानप्रयत्नविवेकम् आदौ उक्तवान्। स्थानप्रयत्नविवेकं ज्ञात्वा अनन्तरं केषां केषां वर्णानां परस्परं सावर्ण्यम् अस्ति इति अवगन्तुं वयं प्रभवामः। अत एव स्थानप्रयत्नविवेकः अत्र उक्तः। सावर्ण्यम् इदानीं बोधनीयं। सावर्ण्यं यदि बुद्धं चेत् प्रश्नस्य उत्तरमपि तदा स्वयं सिद्धं भवति। केचन वर्णाः परस्परं सवर्णाः भवन्ति। तत्र भगवता पाणिनिना सूत्रमिदम् आरचितं, तुल्यास्य प्रयत्नं सवर्णम्। तुल्यास्य प्रयत्नं सवर्णम् इति द्विपदात्मकम् इदं सूत्रम्। यद्यपि तस्य सूत्रस्य अर्थः महता श्रमेण दीक्षितमहोदयेन वर्णितः, अहं तु तात्पर्यं कथयामि अस्य सूत्रस्य। येषां वर्णानां स्थानं प्रयत्नश्च समानो भवतः ते वर्णाः परस्परं सवर्णाः भवन्ति। पुनरपि स्मारयामि, येषां वर्णानां स्थानं प्रयत्नश्च समानो भवतः ते वर्णाः परस्परं सवर्णाः भवन्ति। सूत्रेऽपि अस्ति, तुल्यास्य प्रयत्नं सवर्णम् इति। आस्यम् इत्यस्य स्थानम् इत्यर्थः, प्रयत्नशब्दः तत्रैव अस्ति। अतः वर्णानां स्थानं प्रयत्नश्च समानो भवेतां, तदा एव तेषां सावर्ण्यं भवति इति। इदानीम् अत्र परिशीलयन्तु। ह्रस्वस्य अस्य, दीर्घस्य अस्य, प्लुतस्य अस्य च तत्र कण्ठः स्थानं विवृतं प्रयत्नः। एवञ्च त्रयाणामपि एतेषां वर्णानां स्थानं प्रयत्नश्च समानम्। अतः एतेषां त्रयाणामपि सावर्ण्यम् अस्ति इति ज्ञायते। अत्र सर्वत्रापि परिशीलयन्तु। एतेषां त्रयाणां स्थानं प्रयत्नश्च समानौ। अत्र द्वयोः अपि तत्र स्थानं प्रयत्नश्च समानौ। एतेषां वर्णानां परिशीलनेन इदं ज्ञायते, अकार इकारयोः न सावर्ण्यं। कुतः? स्थानभेदात्। यद्यपि सर्वेषामपि वर्णानां प्रयत्नः समानः, तथापि इकारस्य स्थानम् अन्यत्, अकारस्य स्थानम् अन्यत्। अतः अत्र अकार इकारयोः किं नास्ति? सावर्ण्यं नास्ति। सूक्ष्मेक्षिकया यदि परिशीलयामः तदा अकारः स्वजातीयमेव सावर्ण्यत्वेन परिगृह्णाति, विजातीयम् इकारं न परिगृह्णाति। तथैव अन्येपि वर्णाः। अत्र एकैकः एव खलु स्वरः दर्शितः अस्ति। अतः अत्र परस्पर सावर्ण्यं
स्वस्वहृस्वदीर्घप्लुतानामेव भवति। अन्येषां वर्णानां ये दीर्घप्लुताः सन्ति तैः वर्णैः सह सावर्ण्यं न भवति, सावर्ण्यं नास्ति इति। अतः स्वरेषु एषः निर्णयः जातः अस्ति। आकारस्य प्लुतस्य च सावर्ण्यम् अस्ति इति। एवमेव सर्वेषु वर्णेषु। अत्र व्यञ्जनानि परिशीलयन्तु। अत्र पञ्चानां वर्णानां स्थानं प्रयत्नश्च समानौ, अतः एतेषां पञ्चानां सावर्ण्यमस्ति। अत्र यथा अत्रापि तथैव ककार चकारयोः सावर्ण्यं नास्ति। यद्यपि प्रयत्नः समानः किन्तु स्थानं भिन्नम्, अत एव अनयोः अपि सावर्ण्यं नास्ति। अत्र तु सावर्ण्यस्य प्रश्ने एव न उदेति इति स्थितिः। एवञ्च ते वर्णाः परस्परं सवर्णाः भवन्ति, येषां वर्णानां स्थानं प्रयत्नश्च समानो भवतः। एतावता वर्णानां सावर्ण्यं गृहीतं, तथापि उत्तरं नागतं। किं महोदय उत्तरम् आगतं? नैव आगतं। तदर्थं पाणिनिः सूत्रान्तरं कृतवान्। अणुदित् सवर्णस्य च प्रत्ययः। अस्य सूत्रस्य विषये महान् वाक्यार्थः क्रियते वैयाकरणैः। महाभाष्येऽपि विस्तरेण व्याख्यानं कृतं, किन्तु अत्र तात्पर्यं वक्तव्यमस्ति। तत्सूत्रं बोधयति इदं। किं तत्? अण् नाम अ इ उ इति। किन्तु प्राक्तनपाठे इदमपि अहं बोधितवान्। अस्मिन्नेव सूत्रे परेण नकारेण प्रत्याहारः आश्रितः पाणिनिना इति। अतः ऐ उ रु लु ए ओ ऐ औ ह य व र ल इत्येते वर्णाः प्रविष्टाः अण् प्रत्याहारे। अस्मिन् सूत्रे यः अण् प्रत्याहारः अस्ति, अस्मिन् अण् प्रत्याहारे एते वर्णाः प्रविष्टाः। केवलं त्रयः वर्णाः न, एते वर्णाः नाम अण् प्रत्याहारं प्रविष्टाः अ इ उ रु लृ इत्येते वर्णाः स्वसवर्णानपि गृह्णन्ति। पुनरपि कथयामि। अण् प्रत्याहारं प्रविष्टाः अ इ उ रु लृ ए ओ ऐ औ इत्येते स्वराः स्वसवर्णानपि गृह्णन्ति। यदि अहम् अ इति कथयामि चेत् तदा भवद्भिः कः अर्थः तत्र करणीयः? अ इत्यस्य अर्थः अकारः, आकारः, प्लुतः च, प्लुतश्च इति। एवमेव यदि उकारं कथयामि तत्रापि ह्रस्वस्य दीर्घस्य प्लुतस्यापि ग्रहणम्। अतः यत्र यत्र केवलम् एकस्य स्वरस्य उच्चारणं भवति तत्र सः स्वरः स्वसवर्णं गृह्णाति इति इह व्याकरणशास्त्रे अवश्यं ज्ञातव्यम् इति एकेन सूत्रेण बोधितवान्। तथैव तस्मिन्नेव सूत्रे कु इति अस्ति। अणोदित् तस्मिन्नेव सूत्रेण अपविसर्जनानां कण्ठः इति वाक्ये अस्ति, किन्तु अस्मिन् सूत्रे अणोदित् सवर्णस्य च प्रत्ययः इति सूत्रे उदित् इति अस्ति। उदित् इत्यस्य कः अर्थः? परिशीलयन्तु। अकुह विसर्जनीयानां कण्ठः इति वाक्यम् अवगतमस्ति। तस्मिन् वाक्ये कु इति अस्ति।
कु इति कु इत्यस्य अर्थः कः तत्र उकारस्य इत्संज्ञा अतएव सः ककारः उदित् इति उच्यते यदि उदित् भवति सोऽपि स्वसवर्णं गृह्णाति यतः एतेपि परस्परं सवर्णाः अतः यदि कु इति कथयति पाणिनिः तदा क ख ग घ ङ इत्येते वर्णाः तत्र समुपस्थिताः भवन्ति इत्येव ज्ञातव्यम् इदं च सूत्रं प्रसिद्धमस्ति स्तोश्चुनाश्चुः इति चु इति अस्ति चु नाम च छ ज झ ञ स्व सवर्णान् गृह्णाति उदित्तपि इति कथनात् स्तोश्चुनाश्चुः इति सूत्रे चु इति वर्णसमुदायः स्व सवर्णं गृह्णाति अतः ऐउन् रूलुक् एवुङ् ऐयौच् इत्येतेषु सूत्रेषु सर्वे स्वराः न संगृहीताः इति न मन्तव्यम् अत्र अणुयुत्सवर्णस्य च प्रत्ययः इति सूत्रबलात् वयं सर्वमपि संगृहीतुं शक्नुमः अतः अ इति कथनमात्रेणैव दीर्घस्य प्लुतस्य च तत्र ग्रहणं जातम् एवं अयौत् इत्यत्रापि एकारस्य कथनमात्रेणैव प्लुतस्यापि एकारस्य संग्रहः जातः अतः अक्षरसमाम्नायः इति माहेश्वरसूत्राणामेव अपरं नाम ध्येयम् अक्षरसमाम्नायः इति उच्यते शिवसूत्राणि इत्यपि अभिधीयते माहेश्वरसूत्राणि इत्यपि व्यवहारः क्रियते ब्रह्मराशिः इत्यपि व्यवहारः क्रियते अतः अक्षरसमाम्ना इति मया व्यवहारः कृतः अतः व्याख्यानं कृतम् अतः अक्षरसमाम्नाये अर्थात् माहेश्वरसूत्रेषु सर्वेषां वर्णानां संग्रहः सर्वेषां वर्णानां सर्वेषां स्वराणां संग्रहः नास्ति इति शंका न करणीया एवं रूपेण सर्वे स्वराः तत्र संगृहीताः किम् उत्तरं लब्धम् इति भवान् मन्यते तस्य खलु प्रश्नः एवम् अत्र शिवसूत्रेषु सर्वेषां स्वराणां संग्रहः कृतः इदानीं सूत्रार्थः कथम् अस्माभिः करणीयः तत्र कः उपायः आश्रितः पाणिनिना संक्षेपेण अहं निरूपयितुम् इच्छामि इदं तु प्रसिद्धम् एकं सूत्रमस्ति इको यणचि इदं तु सूत्रं श्रुतं खलु अत्र इकः इति षष्ठ्यन्तं पदं यण् इति प्रथमान्तं पदं अचि इति सप्तम्यन्तं पदं प्रायः षष्ठ्यन्ताः प्रथमान्ताः सप्तम्यन्ताः पंचम्यन्ताश्च शब्दाः विशेषेण उपयुज्यन्ते सूत्रेषु पाणिनिना तत्र कारणमस्ति किं कारणं सः बोधयति यदि अहं षष्ठ्यन्तं शब्दम् उच्चारयामि तदा तस्य शब्दस्य एषः अर्थः इति ज्ञायताम् कोऽयमर्थः तस्य स्थाने इति यत्र कुत्रापि षष्ठ्यन्तस्य उच्चारणं भवति चेत् तस्य अर्थः कः तस्य स्थाने इदानीम् इको यणचि इति सूत्रे इकः इति षष्ठ्यन्तं पदमस्ति तदा तस्य पदस्य अर्थः वर्णनीयः अस्माभिः कथं वर्णनीयः तत्र कथं वर्ण्यते इकः स्थाने षष्ठ्यन्तस्य पदस्य श्रवणमात्रेण तस्य स्थाने इति खलु अतः इकः इत्यस्य अर्थः कथम् अस्माभिः वर्णनीयः
इकः स्थाने इति निर्णयः जातः एव। यदा सप्तम्यन्तस्य पदस्य श्रवणं भवति तदा तस्मिन् परे इति अर्थः। यदा सप्तम्यन्तस्य पदस्य श्रवणं तदा तस्मिन् परे। इको एनचि इति सूत्रे सप्तम्यन्तं पदं किम् अस्ति? इको एनचि इति सूत्रे सप्तम्यन्तं पदं किम्? अचि इति तु सप्तम्यन्तं पदम्। सप्तम्यन्ता पदस्य श्रवणमात्रेण कः अर्थः अस्माभिः ज्ञातव्यः? तस्मिन् परे इति। एवं तर्हि अचि इत्यस्य कः अर्थः वर्णनीयः अस्माभिः? अचि परे। एवं तर्हि पदद्वयोः पदयोः अर्थः इदानीम् अवगतः। किमिति? इकः स्थाने अचि परे। वयम् इदानीं सूत्रार्थं कर्तुमपि समर्थाः। यदि प्रथमान्तं पदं भवति तत् किं बोधयति? प्रायः सः आदेशो वा भवति आगमो वा भवति। आदेशः अथवा आगमः। इको एनचि इति सूत्रे आगमः नास्ति। आगमः कथं ज्ञातव्यः, आदेशः कथं ज्ञातव्यः इति कदाचित् शङ्का उदेति, किन्तु तां शङ्कामपि अत्रैव परिहरामि। यतः तस्य ज्ञाने क्लेशः नास्ति। यः टित्, यः कित्, यः मित् भवति सः आगमः भवति। धुट् इति श्रवणमात्रेणैव निर्णयः अयम् आगमः। यदि कुक्, कुक् टुक्षरि इति उच्यते, कुक् इति उच्यते कित्, तदा निर्णयः किमिति? अयम् आगमः। नुम् इति उच्यते, अयं मित्, तदा निर्णयः किमिति? अयम् आगमः। अतः आगमचिह्नमस्ति। तत्र सः वर्णः टिद् भवेत्, किद् भवेत्, मिद्वा भवेत्। यदि इदं त्रयमपि नास्ति तदा आगमः न। एवं तर्हि कः? आदेशः। एवं तर्हि इको एनचि इत्यत्र यण् इति अस्ति। किमयं टित् उत कित् उत मित्? एवं तर्हि अयम् आगमः न, किन्तु आदेशः। आदेशाः एव अधिकाः। अतः प्रथमान्तं पदं यस्मिन् सूत्रे उच्चारितं भवति तत् किं बोधयति इति चेत् अहमादेशः अथवा अहमागमः इति बोधयति प्रायः। अतः इदानीम् अत्र यण् आदेशो भवति, यण् भवति इत्येव आदेशः इति स्पष्टप्रतिपत्ते उच्यते। किमर्थम् अयम् आगमो वा आदेशो वा इति कदाचित् सन्देहः स्यादिति। सन्देहस्तु न भवति, तथापि स्पष्टप्रतिपत्ते उच्यते यण आदेशः भवति। इदानीं शनैः शनैः सूत्रार्थः वर्ण्यताम्। इकः न, तथा न, इकः स्थाने इत्येव वक्तव्यम्। अहं केवलं पदं श्रावयामि। इकः अचि अचि परे यण् आदेशः भवति। इकः स्थाने अचि परे यण्णादेशः भवति इति। सर्वेषु सूत्रेषु अनया बुद्ध्या एव परिशीलनं करणीयं। कदाचित् प्रत्याहारेषु संशयः उदेति। कीदृशः संशयः? महान् संशयः न। किं विभक्त्यन्तम् इदं पदं स्यादिति। किन्तु सर्वे प्रत्याहाराः अपि हलन्ता एव। अजन्ताः प्रत्याहाराः न सन्ति। एकः प्रत्याहारः अस्ति र इति, अनन्तरं तदनापेक्षितम्। इदानीम् अहं केवलं शब्दस्वरूपं श्रावयामि, तदा
भवद्भिः इदं किं विभक्त्यन्तम् इति वक्तव्यम्। झषि सप्तम्यन्तं पदं यमां द्वितीयान्तं पदं झरि सप्तम्यन्तं पदम् अक्षु सप्तम्यन्तं पदम् अचि अक्षु अचि इति एकवचने अक्षु इति बहुवचने यणः षष्ठ्यन्तं पदम् यणः इति षष्ठ्यन्तमपि भवति प्रथमान्तमपि भवति बहुवचने यण् यणौ यणः प्रायः हलन्तं शब्दं यदि स्मरामः तदा अत्र क्लेशः न भवति। इदं तु प्रसिद्धमेकं सूत्रमस्ति। तस्य सूत्रस्य अर्थं वर्णयित्वा वयम् इदानीं कृतार्थाः भवेम। एचो यवा यावः इति अस्ति सूत्रम्। अत्र एचः इति किं विभक्त्यन्तं पदम्? अयवायावः अत्र अचि इति पदमपि अनुवर्तते। अचि इत्यपि अस्ति इति स्वीक्रियताम्। किं विभक्त्यन्तं पदम्? एवं तर्हि अर्थः वर्णनीयः इदानीम्। एचः अचि अयवायावः एवं सर्वत्रापि सूत्रार्थवर्णनं सुकरं, क्वचित् क्लेशः अस्ति। यत्र केवलं सूत्रेषु प्रत्याहाराः एव श्रूयन्ते तत्र अर्थवर्णनम् अत्यन्तं सुकरम् इति वयं भावयामः। सूत्र में अनेक प्रत्याहार होते हैं। उन प्रत्याहारों की विभक्ति जानकर उससे सूत्र का अर्थ ग्रहण किया जाता है। फलमलमशनाय स्वादुपानाय तोयम् शयनम् अवनिपृष्ठम् वल्कले वाससी च नवधन मधुपान भ्रान्त सर्वेन्द्रियाणाम् अविनयमनुमन्तुम् नोत्सहे दुर्जनानाम् अविनयमनुमन्तुम् नोत्सहे दुर्जनानाम् फलमलमशनाय स्वादुपानाय तोयम् शयनम् अवनिपृष्ठम् वल्कले वाससी च नवधन मधुपान भ्रान्त सर्वेन्द्रियाणाम् अविनयमनुमन्तुम् नोत्सहे दुर्जनानाम् अविनयमनुमन्तुम् नोत्सहे दुर्जनानाम् अविनयमनुमन्तुम् नोत्सहे दुर्जनानाम्। सुभाषित का अर्थ मुझे खाने के लिए फल, पीने के लिए पानी, सोने के लिए भूमि और पहनने के लिए वल्कल इतना ही क्यों न मिले, लेकिन मैं कभी दुर्जन का अविनय सहन नहीं करूंगा। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।